सम्प्रति हव्यकव्यं तथा गतिं लोक सदाशिवो यः आराधितो यश्च ददाति सर्व नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापति सम्प्रति हव्यकव्यं तथा गतिं लोक सदाशिवो यः आराधितो यश्च ददाति सर्व नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापति।